मम प्रियाः श्रद्धेयाः छात्राः श्री लाल बहादुर शास्त्री राष्ट्रीय संस्कृत विद्यापीठेन आयोजितायाम् अस्याम् ई-पाठशालायां तत्र भवतां समेषां स्वागतं व्याहरामि। अस्मिन् पर्याये अस्माभिः रसगंगाधरोपरि आलोचना क्रियते। रसगंगाधरस्य विषयवस्तु अति गहनमस्ति, तथापि सूक्ष्मविचारदृष्ट्या रसगंगाधरस्य या शैली वर्तते, नैयायिकी शैली अस्ति, तत्र सा शैली अस्माभिः आलोचयिष्यते। तया शैल्यापि काव्यतत्त्वानां यः विचारः पंडितराजेन जगन्नाथेन कृतो वर्तते, तेषां विचाराणाम् अपि अस्माभिः आलोचना करिष्यते। आदौ भवन्तः पश्यन्तु, रसगंगाधरस्य कर्ता भवति पंडितराज जगन्नाथः। रसगंगाधरस्य प्रथमानने सः रसगंगाधरस्य महत्त्वं प्रतिपादयितुं लिखति। निमग्नेन क्लेशैर्मनन जलधेरन्तरुदरं मयो नीतो लोके ललितरसगंगाधरमणिः हरन्नन्तरध्वन्तं हृदयमधिरूढो गुणवताम् अलङ्कारान् सर्वानपि गलितगर्भान् रचयतु। अस्मिन् पद्ये सः रसगंगाधरस्य महत्त्वं प्रतिपादयति। तस्य रसगंगाधरस्य पाठकल्पनायां तत्र ये पाठाः निर्धारिताः सन्ति, प्रायशः 8 पाठाः अत्र निर्धारिताः सन्ति। अस्माभिः पञ्चमपाठ्यांशः अधुना आलोचयिष्यते। अस्मिन् पाठ्यांशे एते वक्ष्यमाणाः विषयाः सन्ति। ते यथा शृंगार करुण शान्तादिक्रमेण रसानां विभागवण्टनं, शान्तरसस्थापनं, स्थायी भावाः, शृंगारभेदाः, वागर्थाविव संपृक्तो इत्यादौ अप्ययलिखितस्य मतखण्डनं, विप्रलम्भ शृंगारस्य ये पंचभेदाः ममटेन प्रतिपादिताः तेषांगपि खण्डनं, वीररसस्य प्रकारभेदाः अपि च हास्यरसस्य प्रकारभेदाः इति एते 7 विषयाः अस्माभिः अस्मिन् पाठ्ये आलोचयिष्यन्ते। आदौ भवन्तः पश्यन्तु, रसास्तावत् नवविधाः इति आचार्य जगन्नाथस्य अभिप्रायः। पंडितराज जगन्नाथः शान्तरसस्यपि स्थापनं करोति। शृंगार हास्य करुण रौद्र वीर भयानक विभत्स अद्भुत शान्ताश्च नवनाट्यरसा स्मृताः इति भरतमुनिना यदुक्तम्। 8 नाट्यरसा स्मृताः इत्यपि कुत्रचित् पाठः दृश्यते। शान्तोऽपि नवमो रसः इति ममटेन अपि उक्तमस्ति। अनेन क्रमेण शान्तरसविषये यद्यपि महती चर्चा वर्तते, तथापि पंडितराज जगन्नाथस्य मतेन शान्तरसस्य व्यवस्था प्रकल्पिता अस्ति। शान्तरसविषये केचित् वदन्ति शान्तस्य समसाध्यत्वात् नटेपि तत् असंभवात् न शान्तस्तत्र युज्यते। अर्थात शान्तस्य समसाध्यत्वात् नटे च सः समः कदाचित् न संभवति। अतः 8 एव रसाः नाट्ये न शान्तस्तत्र युज्यते। 8 एव रसाः इति केचित् वदन्ति। एतदर्थं भरतमुनेः अपि नाट्यशास्त्रीय कारिकं ते एवं कथयन्ति 8 नाट्यरसाः स्मृताः इति। परन्तु कुत्रचित् संस्करणेन नवनाट्यरसाः स्मृताः इत्यपि पाठः उपलभ्यते। तत्र ये तावत् शान्तरसं न स्वीकुर्वन्ति तेषां मते नाट्ये तु शान्तरसस्य कल्पना कर्तुं न शक्यते, परन्तु श्रव्यकाव्ये शान्तरसस्य कल्पना अवश्यं कर्तुं शक्यते। पंडितराज जगन्नाथोऽपि नाट्ये शान्तरसस्य स्थापनं कर्तुं वाञ्छति। सः कथयति, न कस्यचित् रसस्य प्रतिपादनकाले अभिनयकाले नटः कस्यचित् रसस्य आस्वादनं करोति, न कस्यचित् रसस्य भावना तदुपरि आपतति। तर्हि शान्तरसस्य अभिनयकाले कथं सः शान्तरसम् अभिनेतुं न शक्ष्यति? अत्र किमपि कारणं नास्ति। तत्र अस्मिन् विषये भट्टोत्कचस्यापि एकं मतम् अस्माभिः दृश्यते। सः कथयति, तत्र नायकस्य कवेः श्रोतुः समानानुभवस्ततः तन्मतेन नाट्यस्य प्रदर्शनकाले कविः सहृदयः नटश्च एतेषां समानानुभवो भवति इति।
अस्मिन् विषये पण्डितराज जगन्नाथः अपि कथयति नटः कस्यचित् भावस्य अनुभोक्ता न भवति स्वयं नानुभवति यथा वीररौद्रादीनाम् अभिनयकाले सः निरपेक्षः तिष्ठति तथा शान्तस्य अभिनयकाले सः निरपेक्षः स्थास्यति। अतएव शान्तरसस्य अभिनये तत्र काचित् बाधा नास्ति। पण्डितराजः स्वयं लिखति तत्र न च नटस्य समाभावात् तत् अभिनय प्रकाशकत्वात् अनुपपत्तिरिति वाच्यं तस्य भयक्रोधादेः अपि अभावेन तदीय तत् अभिनय प्रकाशकतायाः अपि असंगत्यापत्तेः। शान्तरसस्य स्थापनानन्तरं पण्डितराज जगन्नाथः तत्र स्थायीभावानां विषये आलोचनं करोति। तत्र सः कथयति आप्रबन्धं स्थिरत्वात् अमीषां भावानां स्थायित्वं यदि कश्चित् वदति चित्तवृत्तिविशेषरूपाणाम् अमीषाम् आशुविनाशित्वेन स्थिरत्वं दुर्लभं तत्र वासनारूपतया स्थिरत्वं तु व्यभिचारी व्यतिशक्त वासनातिरूपतया स्थिरत्वं तु व्यभिचारी व्यतिः प्रसक्तम् इति न वाच्यं। यतः यद्यपि भावः चित्तवृत्तिविशेषः स्थायीरूपेण स्थातुं नार्हति अतएव स्थायीभावस्य स्थायित्वं कथं यतः भावाः चित्तवृत्तिविशेषाः चञ्चलाः भवन्ति। तथापि जगन्नाथस्य एवम् अभिप्रायः आप्रबन्धं स्थिरत्वात् एते भावाः स्थायीभावाः इति उच्यन्ते। आप्रबन्धं स्थिरत्वात् इति उक्ते आदितः अन्तिमं यावत् एते भावाः तिष्ठन्ति परन्तु व्यभिचारी भावाः जलबुद्बुदसमानाः कियत्कालं स्थित्वा पुनः ते विलीयन्ते अतएव ते व्यभिचारिणः इति उच्यन्ते। परन्तु स्थायीभावानां तादृशी गतिर्नास्ति तत्र विरुद्धैरविरुद्धैर्वा भावैर्विच्छिदते न जः एवमपि स्थायीभावस्य लक्षणमस्ति। विरुद्धाः भावाः अविरुद्धाः वा भावाः तस्य कामपि क्षतिं कर्तुं न समर्थाः भवन्ति। विरुद्धैरविरुद्धैर्वा भावैर्विच्छिदते न जः आत्मभावं नयत्यासु सस्थायी लवणाकरः यथा लवणाकरः समुद्रः लवणाक्तः भवति तत्र मधुरतायाः प्राबल्यं जायतां नाम अन्यस्य कस्यचित् रसस्यपि प्राबल्यं जायतां नाम तत्र सर्वमपि लवणमयं भवति। तद्वत् स्थायीभावस्य ये विरुद्धाः अविरुद्धाः वा भावाः सन्ति तेषां प्रयोगात् वा तेषाम् उपस्थितौ अपि स्थायीभावस्य स्थायित्वं न नश्यति। समुद्रतुल्यः असौ स्थायीभावः विशालः गम्भीरश्च अस्ति। स्थायीभावस्य लक्षणप्रसंगे प्राचीनैरपि उक्तं विरुद्धैरविरुद्धैर्वा भावैर्विच्छिदते न जः आत्मभावं नयत्यासु सस्थायी लवणाकरः चिरं चित्तेव तिष्ठन्ते सम्बध्यन्तेऽनुबन्धिभिः रसत्वं ये प्रपद्यन्ते प्रसिद्धा स्थायिनोत्रते। चिरमिति व्यभिचारी वारणाय अनुबन्धिभिः विभावादैः इति उक्तं। सजातीय विजातीयैः अतिरस्कृतिमूर्तिमान् यावत् रसं वर्तमानः स्थायीभावः उदाहृतः इत्यपि स्थायीभावस्य लक्षणम् उक्तमस्ति। व्यभिचारी भावानां तु स्थायीभाववत् चिरस्थायित्वं नास्ति। जल बुद्बुद समानाः एते व्यभिचारी भावाः भवन्ति कदाचित् आगच्छन्ति कदाचित् लीयन्ते परन्तु स्थायीभावः आप्रबन्धं स्थिरः भवति अतः तस्य स्थायीभावत्वसंज्ञा विहिता। अनन्तरं तत्र भावानां लक्षणम् अपि पण्डितराज जगन्नाथः रसगंगाधर लिखति। तत्र स्त्रीपुंसयोः अन्योन्यालम्बनः प्रेमाख्यः चित्तवृत्तिविशेषः रतिः स्थायीभावः गुरुदेवता पुत्रादि आलम्बनस्तु व्यभिचारी एवमपि पुत्रादि वियोगः मरणादिजन्म वैक्लव्याख्यः चित्तवृत्तिविशेषः शोकः एवं रूपेण सह स्थायीभावानां तत्र लक्षणम् अपि प्रददाति। तत्र नित्यानित्य वस्तु विचार जन्म विषय विरागाख्यः निर्वेदः गृहकलहादिषु व्यभिचारी यदि गृहकलहे एवं भावः आगच्छति तर्हि सः निर्वेदः व्यभिचारी भवति। परन्तु नित्य वस्तु विचार जन्म यदि सः भावः भवति तर्हि सः भावः निर्वेदः भवति जः निर्वेदः शान्तरसस्य स्थायीभावः। एवमपि भयस्य लक्षण प्रसंगे जगन्नाथः कथयति व्याघ्रदर्शनादिजन्म
परमानर्थ विषयकः वैक्लवाख्यः चित्तवृत्तिविशेषः भयम्। यदि व्याघ्रादि दर्शनं भवति कदाचित् हानिकारकस्य जीवस्य दर्शनं जायते कदाचित्, तदानीं मनसि यः वैक्लवाख्यः चित्तवृत्तिविशेषः जायते सः चित्तवृत्तिविशेषः भयमिति उच्यते। तर्हि त्रासः इति कश्चित् व्यभिचारी भावो वर्तते। भयत्रासयोः मध्ये किं भेदकम् इति जिज्ञासायामपि जगन्नाथः कथयति। औत्पातिकप्रभवः त्रासः स्वापराधद्वारोत्थं भयमिति भयत्रासयोः भेदमाहुः। अपरे केचित् कथयन्ति औत्पातिकप्रभवः त्रासः स्वापराधद्वारोत्थं भयमिति भयत्रासयोः भेदः। एवं क्रमेण स्थायीभावानां लक्षणम् उक्त्वा तत्र शृङ्गारस्यपि भेदं करोति जगन्नाथः। शृङ्गारः रसेषु मुख्यः भवति, शृणाति, विषमदशा प्रापणेन हिनस्ति युवकान् इति शृङ्गारः। शृङ्गं नाम मन्मथोद्भेदः, शृङ्गात् आरः शृङ्गारः इति उच्यते। स च शृङ्गारः द्विविधः भवति, संभोगशृङ्गारः विप्रलम्भशृङ्गारश्च। तत्र शृङ्गारविप्रलम्भयोः मध्ये किं पार्थक्यम् इति चेत् केचित् वदन्ति नायक नायिका मध्ये यदि दूरता वर्तते, देशान्तरस्थितित्वं वर्तते, तर्हि कदाचित् विप्रलम्भः स्यात् इति। परन्तु अस्मिन् प्रसङ्गे जगन्नाथस्य मतं भिन्नमस्ति। सः कथयति तथा नास्ति। उभयोः मध्ये यदि चित्तवृत्तिविशेषः एकाकारः भवति तर्हि दूरे विद्यमाने अपि उभयोः मध्ये संयोगशृङ्गारत्वं भवेत्। एकत्र विद्यमानत्वे अपि यदि उभयोः मध्ये चित्तवृत्तिविशेषः भिन्नः भवति तर्हि तत्रापि विप्रलम्भस्य सम्भवात्। एतदर्थं सः कथयति एकस्यां सज्जायां नायकः अस्ति, नायिका च अस्ति, परन्तु अभिमानवशात् यदि उभयोः मध्ये सम्पर्कः नास्ति, आलापो नास्ति, तर्हि तत्रापि विप्रलम्भस्य प्रदर्शनात्। अतएव एकत्र विद्यमानत्वेपि शृङ्गारः स्यात्, भिन्नदेशस्थितित्वे अपि विप्रलम्भः स्यात् इति यदि उच्यते तर्हि तत् न समीचीनमिति पण्डितराजस्य अभिप्रायः। सः संभोगशृङ्गारस्य उदाहरणार्थं सहिता सविधेप्यनीश्वरा सफलीकर्तुमहो मनोरथान् दयिता दयिताननाम्बुजं धरमीलन्नयना निरीक्ष्यते इति पद्यम् उदाहरति। विप्रयोगस्यपि उदाहरणप्रसङ्गे सः कथयति वाचो माङ्गलिकीः प्रयाणसमये जल्पत्यनल्पं जने। एवं रूपेण तत्र श्लोकानाम् अवतारणा तेन कृतास्ति। विप्रलम्भशृङ्गारस्य पञ्चभेदाः ममटेन प्रतिपादिताः सन्ति। अभिलाषः, विरहः, ईर्ष्या, प्रवासः, शापः इति भेदेन विप्रलम्भस्य ये पञ्चभेदाः ममटेन निरूपिताः आचार्य जगन्नाथः तत् न स्वीकरोति। सः कथयति विप्रलम्भशृङ्गारस्य एते ये भेदाः प्रोक्ताः तेषां भेदानां मध्ये किमपि वैलक्षण्यं न दृश्यते इति कृत्वा एते पञ्चभेदाः पञ्चभेदरूपेण न गणनीयाः। अपि च विप्रलम्भशृङ्गारस्य एकः एव भेदः विप्रलम्भशृङ्गारः अस्तु इति तस्य अभिप्रायः, न तु विप्रलम्भस्य पञ्चभेदाः। चित्रमीमांसायाम् अप्यदीक्षितः वागर्थविवसंपृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ इति यत् पद्यमस्ति तत् रघुवंश महाकाव्यात् तत् पद्यम् आनीय अप्यदीक्षितः अत्र कथयति अत्र संभोगशृङ्गारः अस्ति इति। परन्तु पण्डितराज जगन्नाथः अप्यदीक्षितस्य एतादृशं मतं न स्वीकरोति। सः कथयति अत्र शृङ्गाररसः कदाचित् नास्ति, परन्तु शिवपार्वती विषयकः कविगतः रतिभावः अत्र वर्तते। अतएव भावत्वेन अस्य पद्यस्य गणनं स्यात्, न तु शृङ्गाररसस्य। एतदर्थं सः लिखति पार्वती परमेश्वर विषयक प्रधाने निरतिशय प्रेम्णः गुणिभावात् न हि गुणीभूतस्य रत्यादेः रसध्वनि व्यपदेश हेतुत्वं युक्तं। तत्र एवं रूपेण आचार्य जगन्नाथः रसानामपि उदाहरणं प्रस्तौति। तत्र काव्यप्रकाशे रौद्ररसस्य उदाहरण प्रसंगे ममटेन यत् उदाहृतं
कृतमनुमतं दृष्टं वा जैरिदं गुरुपातकं मनुज पशुभिः निर्मर्ज्यादैः भवद्भिरुदायुधैः नरकरिपुणा सार्धं तेषां सभीम किरीटिनां मयमहं अश्रुमोद मेदो मांसैः करोमि दिशां बलिम् इति ममटः जत् पद्यम् उदाहरति वेणीसंहारस्य पद्यम् आनीय उदाहरणरूपेण प्रस्तौति। अत्र पंडितराजः जगन्नाथः वैमनस्यं प्रतिपादयति। सः कथयति अत्र तथाविधा ओजस्विनी रचना नास्ति, अतएव अत्र रौद्ररसस्य उदाहरणत्वं मास्तु। कवेः रचनायाम् अक्षमत्वम् अत्र वर्तते इति पंडितराज जगन्नाथस्य अभिप्रायः। एवं रूपेण ममटस्य उदाहरणे अपि पंडितराजः स्वसम्मतं न प्रददाति। वीररसस्य प्रसंगे पंडितराजः कथयति वीरः चतुर्धा इति दान दया युद्ध धर्मभेदेन प्राचीनैः चतुर्भेदः कृतः असौ रसः, परन्तु पंडितराजस्य अत्र अन्यत् किमपि मतं वर्तते। सः वीररसस्य अष्टविधत्वं स्वीकरोति। आदौ प्राचीनानां मतं सः आलोचयति, ततः सः स्वकीयं मतम् अपि प्रददाति। तत्र दानवीर प्रसंगे वीररसस्य एते ये चत्वारः भेदाः सन्ति दान दया युद्ध धर्मरूपेण, तत्र दानवीरस्य उदाहरण प्रसंगे सः लिखति कियदिदमधिकं मे यद्विजायार्थयित्रे कवचमरमणीयं कुण्डले चार्पयामि अकरुणमवकृत्य द्राक्कृपाणेन निर्जत् बहलरुधिरधारं मौलिमावेदयामि। द्विजवेशाय इन्द्राय कवचकुण्डलदानोद्यतस्य कर्णस्य तद्दानविस्मितान् सभ्यान् प्रति उक्तिः। अस्मिन् पद्ये जाचमानः आलम्बनं तदुदीरिता स्तुतिः उद्दीपिका कवचादीनां वितरणं तत्र लघुत्व बुद्ध्यादिकं च अनुभावः मे इति अर्थान्तर संक्रमित वाच्यध्वनि उपस्थापितः गर्भः स्वकीय लोकोत्तर पितृजन्यत्वादि स्मृतिं च संचारिणु वृत्तिरपि अत्र तत्तदर्थानुरूपोद्गम विराम शालितया सहृदयेक चमत्कारिणी तथा ही उत्साहपोषकं कवचकुण्डलादि समर्पणं तथा ही उत्साहपोषकं कवचकुण्डलयोः लघुत्वनिरूपणं विधातुं पूर्वार्धे तदनुकूल शिथिल बन्धात्मिका रचना, उत्तरार्धे तु मौलितः प्राक् वक्तृगत गर्भोत्साह परिपोषणाय उद्धता, ततः परं ब्राह्मणे सविनयत्वं प्रकाशयितुं तन्मूलीभूतं गर्भराहित्यं ध्वनयितुं पुनः शिथिला एव रचना। अतः एव आवेदयामि इति उक्तं, न तु ददामि वितरामि वा। दानवीरस्य उदाहरणत्वेन इदं पद्यं तु नोदाहर्तव्यम् इति पंडितराज जगन्नाथः प्रकाशयति। तस्मिन् प्रसंगे सः अन्यत् एकं पद्यम् उदाहरति यत् पद्यं दानवीरस्य उदाहरणं भवितुं नार्हति। पद्यं यथा यस्योद्दाम दिवा निसार्थि विलसत् दान प्रवाह प्रथा माकर्ण्यावनिमण्डलागत व्यत् बंदीन्द्र वृंदाननात् ईर्ष्या निर्भर फुल्ल रोम निकर व्यावल दुग्ध स्रवत् पीयूष प्रकरै सुरेन्द्र सुरभिः प्रावृट्पयोदायते। अत्र इंद्र सभायां जे निरीक्षकाः सन्ति ते सर्वे आलम्बन विभावाः अवनिमण्डलागत व्यत् बंदीन्द्र बदनार बिंद निर्गत राजदान वर्णन उद्दीपितः उधः प्रसृत पीयूष प्रकरैः अनुभावितः असूयादिभिः संचारिभिः परिपोषितः अपि कामगविगतः उत्साहः राजस्तुति गुणीभूतः इति नरसव्यपदेश हेतुः। यद्यपि अत्र कामधेनुगतस्य दानवीरत्वस्य प्रतीतिर्भवति, तथापि कवेः राजस्तुतेः अंगरूपेण एतत् सर्वं वर्तते। अतएव राजस्तुतेः प्रामुख्यत्वात् भावस्य अपि स्थितिः अत्र स्यात्, न तु दानवीरस्य। अतएव इदं पद्यं दानवीरस्य उदाहरणरूपेण न गणनीयम्। एवं रूपेण वीररस विषये जगन्नाथः प्राचीनानां मतम् आलोचयति। धर्मवीर उदाहरण प्रसंगे सः कथयति सपदि विलय मेतु राज्यलक्ष्मी
उपरि पतन्तु अथवा कृपाणधाराः अपहरतु तरां शिरः कृतान्तः मम तु मतिर्न मनागपेति धर्मात्। एषः अधर्मेण अपि रिपुर्जेतव्यः इति वदन्तं प्रति युधिष्ठिरस्य उक्तिः। अत्र धर्म विषयः आलम्बनं न जातु कामात् न भयात् न लोभात् धर्मः त्याज्यः इति कथनात् वा इति विद्यमानत्वात् अत्र धर्मवीरस्य प्रतीतिर्भवति। शिरच्छेदादि अंगीकारः अत्र अनुभावरूपेण अपि वर्तते। धृतिः संचारिणी संचरी भावत्वेन धृतिरपि वर्तते। एतेषां संयोगेन अत्र धर्मवीररसः प्रादुर्भूतः भवति, सहृदयैः आस्वाद्यते च। एवं क्रमेण प्राचीनानुरोधेन पंडितराजः जगन्नाथः सः पुनः वीररसस्य अन्यान् चतुर्भेदान् प्रदर्शयितुं पथ परिष्कारं करोति। सः कथयति वस्तुतस्तु बहवः वीररसस्य शृङ्गारस्यैव प्रकाराः निरूपयितुं शक्यन्ते। कथं न प्राचीने एव सपदि विलयमेतु इत्यादि पद्ये मम तु मतिर्न मनागपैति सत्यात् इति चरमपाद व्यत्यासेन पद्यांतरतां प्रापिते सत्यवीरस्य अपि संभवात्। अर्थात प्राचीनं यत् पद्यम् अस्माभिः उदाहृतं सपदि विलयमेतु इत्यादि रूपेण तस्य पद्यस्य यदि अन्तिमचरणम् अस्माभिः एवं क्रियते ममापि मतिर्न मनागपैति सत्यात् तर्हि तत् पद्यं सत्यवीरस्य उदाहरणम् अपि भवितुम् अर्हति। यदि सत्यवीरस्य अंगीकारः क्रियेत तर्हि कोऽपि शङ्कते कोऽपि पृच्छेत् सत्यस्य अपि धर्मान्तर्गततया धर्मवीरस्य एव तत्र ज्ञानं भवतु सत्यवीरस्य कथम् इति एवं शंका न करणीया इति पंडितराजस्य अभिप्रायः। सः कथयति दानदययोः अपि तदन्तर्गततया तद्वीरयोः अपि धर्मवीरात् पृथक् गणना अनुचित्यात्। तन्मतेन यदि सत्यवीरः धर्मवीरे अंतर्गतः भवति तर्हि दानवीरस्य या स्थितिर्वर्तते अथवा दयावीरस्य या स्थितिर्वर्तते प्राचीनैः यदुक्तं तयोः अपि पृथक् गणनम् अनुचितं। यतः वीररसे तयोरपि गणनं स्यात्। अतएव वीररसस्य एते चत्वारः भेदाः अपि कल्पयितुं न शक्यन्ते। यदि वीररसस्य प्राचीनानाम् उक्ति अनुसारेण चत्वारः भेदाः क्रियन्ते तर्हि अस्माकं मतेन अपि अपरे चत्वारः भेदाः भवितुम् अर्हन्ति इति पंडितराजस्य अभिप्रायः। पुनः सः कथयति पाण्डित्यवीरोऽपि प्रतीयते। एतदर्थं सः स्वरचितम् एकं पद्यम् उदाहरति। अपिवक्तिगिराङ्पतिः स्वयं यदि तासामधिदेवतापि वा अयमस्मि पुरोहयानन स्मरणोल्लङ्घित वाङ्मयां बुधिः। अत्र बृहस्पति प्रभृतयः आलम्बन रूपेण वर्तन्ते। सभादिदर्शनम् उद्दीपित सभादिदर्शनम् उद्दीपन विभावः वर्तते। निखिल विद्वत् तिरस्कारः अनुभाव रूपेण वर्तते। गर्वेण संचारिणा पोषितः उत्साहः अत्र वक्तुः प्रतीयते। अतः अत्र पाण्डित्यवीरत्वं स्यात्। यदि उच्यते युद्धवीरत्वं भवतु वादस्य युद्धवीरान्तर्गतत्वात् तर्हि तद्वारणाय पंडितराजः कथयति धर्मवीरे किं ब्रूयाः। अर्थात एवं भवन्तः वक्तुं न शक्नुवन्ति यतः इतोपि अग्रे क्षमावीरः इति अस्माभिः वीरस्य अपरः कश्चित् भेदः प्रदर्श्यते। तत्र उदाहरणरूपेण सः प्रस्तौति अपि बहल दहन जालं मूर्ध्नि रिपुर्मे निरन्तरं धमतु पातयतु वा असिधाराम् अहं अणुमात्रं न किंचित् आभासे। कस्यचित् क्षमावतः इयम् उक्तिर्वर्तते। एतदनन्तरं पुनः जगन्नाथः कथयति बलवीरे किं वा स्यात्। अर्थात बलवीरस्य उदाहरणं किं वा अस्माभिः दातुं न शक्यते। अर्थात बलवीरस्य गणना अपि अस्माभिः कर्तुं शक्यते। तत्र सः उदाहरति परिहरतु धरां फणिप्रवीरः सुखमयतां कमठोपितां विहाय अहमिह पुरहुत पक्षकोणे निखिलमिदं जगदण्डकं वहामि। पुरहुतं प्रति एषा गरुत्मतः उक्तिर्वर्तते। इन्द्रं प्रति गरुडस्य इयम् उक्तिः। यदि उच्यते अपिवक्ति इति पद्ये परिहरतु धराम् इति पद्ये च गर्भः एव वर्तते न उत्साहः। मध्यमपद्ये तु धृतिरेव ध्वन्यते। अतः भावध्वनिरूपेण एतेषां गणना भवतु न तु रसध्वनिरूपेण। एतस्याः शङ्कायाः समाधाने पंडितराजः ब्रूते
तर्हि युद्धविरादिषु अपि गर्भादिध्वनिताङ्गेव किं न ब्रूयाः रसध्वनि सामान्यमेव वा किं तद् व्यभिचारिध्वननेन गतार्थयेः। यदि अत्रापि भावध्वनिः वर्तते इति उच्यते तर्हि युद्धविरादि यत् उदाहृतं भवद्भिः तत्रापि भावत्वम् आगच्छति। अतः अस्माभिः यत् पद्यम् उदाहृतं वा वीररसस्य अपरे ये चत्वारः भेदाः अस्माभिः आकलिताः तेषु भावध्वनिः अस्तु इति यदुच्यते भवद्भिः तत् न समीचीनम्। एवं विचारः क्रियेत चेत् तर्हि केनचित् प्रकारेण कुत्रचित् अपि भावस्य स्थितिः द्रष्टुं शक्यते। तद्दृष्ट्या तत्र भावध्वनिः भवतु इति वक्तुं न शक्यते। प्राधान्येन व्यपदेशाः भवन्ति। अतः यत्र रसः ध्वन्यते सः शृङ्गारः भवतु, वीरो वा भवतु, रौद्रो वा भवतु, जकोऽपि रसः भवतु, तत्र केनचित् प्रकारेण कस्यचित् व्यभिचारी भावस्य अपि स्थितिः वर्तते। परन्तु तादृशीं व्यभिचारी भावस्य स्थितिं नीत्वा तत्र व्यभिचारी भावः ध्वन्यते इति वक्तुं न शक्यते। अनन्तरम् आचार्यः पण्डितराज जगन्नाथः हास्यरसविषये किञ्चित् प्रकाशयति। हास्यरसस्य महती उपयोगिता वर्तते। अधुनापि दृश्यते अस्माकं समाजे लाफिङ्ग् क्लब इत्यादीनां निर्माणम् अपि कृतमस्ति। यदि हास्यं नास्ति जीवने तर्हि जीवनस्य निरर्थकत्वं भवति। अतः प्राचीनैः एवं विचिन्त्य हास्यरसस्य स्थानं कल्पितवन्तः। स च हास्यरसः सर्वैः अपि जीवने अनुभूयते। हास्यरसस्य विद्यमानत्वे जीवनं पूर्णाङ्गं भवति। अधुना तस्मिन् हास्यरसविषये जगन्नाथः किम् आलोचयति पश्यामः। हास्यरसस्य स्थायीभावः हासो भवति। उदाहरणप्रसङ्गे जगन्नाथः प्रकाशयति श्रितातपादैर्विहिते निबन्धे निरूपिता नूतनयुक्तिरेषा अंगम गवांग पूर्वमहोपवित्रं कथं न वा रासवधर्मपत्न्यः तार्किकपुत्रः अत्र आलम्बनं तदीया निशङ्कौक्तिः उद्दीपिका रदन प्रकाशादिः उद्वेगादयश्च अनुभावत्वेन अत्र वर्तन्ते व्यभिचारी रूपेण च वर्तन्ते। अर्थात रदन प्रकाशिकादिः अनुभावरूपेण उद्वेगादिः व्यभिचारी रूपेण अत्र वर्तन्ते। अस्मिन् विषये सः हास्यरसस्य भेदं करोति। आदौ हास्यरसः द्विविधः भवति आत्मस्थः परस्थः इति च। आत्मस्थः परसंस्थश्च यस्य भेदद्वयं मतम्। आदौ हास्यरसस्य भेदद्वयं जगन्नाथेन प्रकल्पितं। न केवलं जगन्नाथेन, अयं हास्यरसः मुनिना भरतेन अपि तत्र प्रतिपादितः अस्ति नाट्यशास्त्रे। तदनुसारेण जगन्नाथः अग्रे भरतस्य मतमपि सारयति। सः कथयति आत्मस्थः परसंस्थश्चेत् यस्य भेदद्वयं मतं तर्हि आत्मस्थः हास्यरसः कथं जायते। आत्मस्थो द्रष्टुरुत्पन्नः विभावे क्षणमात्रतः हसन्तमपरं दृष्ट्वा विभावश्चोपजायते। द्रष्टुः विभावदर्शनेन दर्शकस्य यः हासः जायते सः हासः आत्मस्थः इति उच्यते। यदा हसन्तम् अपरम् अवलोक्य कश्चित् हसति तदानीं सः हासः परस्थः इति उच्यते। अनन्तरम् उत्तम मध्यम अधम भेदेन हास्यरसस्य भेदत्रयं प्रकल्पितं। पुनः तत्र हास्यरसस्य अपि अन्ये भेदाः सन्ति। कथं द्वि भेदत्वमाधारीकृत्य षड् प्रकाराः भवन्ति तत्र प्रकारान् प्रदर्शयितुम् आलोचयति जगन्नाथः। उत्तमानं मध्यमानं नीचानमप्यसौ भवेत् त्र्यवस्थः कथितस्तस्य षड्भेदाः सन्ति चापरे। तत्र उत्तमे हासस्य भेदद्वयं, मध्यमे हासस्य अन्यत् भेदद्वयं, अधमे पात्रे हासस्य अन्यत् भेदद्वयं वर्तते। अतः साकल्येन हास्यरसः षड्विधः भवति। तत्र लक्षणप्रसङ्गे सः कथयति कस्य निकटे कः रसः अस्ति तस्य रसस्य किं वा लक्षणं। स्मितं च हसितं प्रोक्तं उत्तमे पुरुषे बुधेहि। तत्र जे उत्तमाः पुरुषाः सन्ति तेषां सविधे स्मितं हसितं च इति हास्यरसस्य भेदद्वयं भवेत् विहसितं चोपहसितं मध्यमे नरे। जे मध्यमाः सन्ति तेषां निकटे विहसितं उपहसितं च इति हास्यरसस्य भेदद्वयम्। अधमपात्राणां निकटे अपहसितं अतिहसितं च इति भेदद्वयं वर्तते। तर्हि अधुना
येषां षड्भेदानां लक्षणमपि जगन्नाथेन उच्यते। तत्र स्मितस्य लक्षणम् ईषत्फुल्लकपोलाभ्यां कटाक्षैरप्यनुल्लुणः अदृश्य दशनो हासः मधुरः स्मितमुच्यते। यस्मिन् हासे दशनस्य दर्शनं न जायते एवं रूपेण यत्र हासः क्रियते सः हासः स्मितहासः इति उच्यते। वक्त्रनेत्रकपोलैश्चेत् उत्फुल्लैरुपलक्षितः किञ्चित् लक्षितदन्तश्च तदा हसितमिष्यते। किञ्चित् लक्षितदन्तः यस्मिन् हासे दन्तानां दर्शनं किञ्चित् भवति, अल्पमात्रेण भवति, तत्र हसितमिति उच्यते। सशब्दं मधुरं कायगतं वदनरागवत आकुञ्चिताक्षिमन्द्रं च विदुर्विहसितं बुधाः। शब्दः यत्र जायते हासे कायगतं वदनरागवत आकुञ्चिताक्षि मन्द्रं च एवं यत्र जायते अवस्था विशेषः तत्रापि विहसितं भवति। पुनः निकुञ्चितांश शीर्षश्च जिह्मदृष्टि विलोकनः उत्फुल्लनासिको हासः नाम्ना उपहसितं मतम्। स्थानजः साश्रुदृष्टिः आकम्पस्कन्धमूर्धजः सारङ्गदेवेन गदितः हासोपहसिता उभयः। सारङ्गदेवः एवं रूपेण मूलतः हास्यरसस्य भेदान् करोति। सारङ्गदेवात् पूर्वमपि अस्माकम् आचार्यः भरतः नाट्यशास्त्रे अनेन क्रमेण हास्यरसानां भेदानपि करोति। पुनः स्थूलकटुध्वानो बाष्पपुरप्लुतेक्षणः करोपगूढपार्श्वश्च हासो अतिहसितं मतम्। इदं भवति अतिहसितस्य हासस्य लक्षणम्। एवं रूपेण हास्यरसानां भेदाः आचार्येण प्रतिपादिताः सन्ति। रसस्तावत् एकः महान् विषयः, अन्यान्यपि उदाहरणानि सन्ति रसानां। तत्र एतावत् पर्यन्तम् अस्माभिः पाठ्यांशः कल्पितः अस्ति। पुनः इतोपि अग्रे अन्यस्य अंशस्य आलोचना अस्माभिः विधीयते। तावत् सावधानतया भवन्तः तिष्ठन्तु।